मध्वर्यवो भरतेन्द्राय सोममामत्रेभिः सिञ्जता मध्यमुन्धाः कामीः वीरस्सुदामस्य वेदिम् जुहोदवृष्णे दधि देशवष्टि अध्वर्यभोजो अपोपग्रिवांसम् वृत्रम् जगानासन्येव वृक्षम् तस्माजेतम् भरतद्वसायम् एष इन्द्रो अर्हति प्रीतिमस्य अध्वर्यभोजो दृभीकम् जगानयोगाभुदा जतपरिमरणम् तस्माजेतमन्तरिक्षेण मातमिन्द्रम् सोमैरोर्णोदजोर्णवस्त्रैः अध्वर्यभोजपुराणम् जघाननव चक्वांसम् नपतिम् च बाहून् यो अद्भुतमव नीचाबाधेतमिन्द्रम् सोमस्य मृजेहीनोत अध्वर्यभोजस्वस्वम् जघानजस्वष्णमसुषम् योऽव्यंसम् यः पिप्रम् नमोचिम् योरुधिक्राम् तस्मायिन्द्रायाम् धसो जुहोत अध्वर्यवायश्चरम् संवरस्य पुरो विभेदास्मनेव पूर्वीः यो भर्तिरः शतमिन्द्रः सहस्रमभावध्वरदासोममस्मै अध्वर्यवोजशरमासहस्रम् भूम्याः उपस्थेव वज्जघन्वान् उत्सस्यायोरदिदिग्वस्य वीराण्यावृणग्भरदासोममस्मै अध्वर्यभोजन्नरः कामयाद्वे श्रुतीवहन्तो न सथातदिन्द्रे गभस्तिभूतम् भरतः श्रुतायेन्द्राय सोमम् यज्ञभोजुहोत अध्वर्यवः कर्तना श्रुतिमस्मेव नेरभूतम् वनगुन्नायध्वम् युषानो अस्त्यमभिवापसे भजिन्द्राय सोमम् मधिरम् जुहोत अध्वर्यवः पयसो धर्यथागोः सोमे भिरीम् वृणता भोजमिन्द्रम् वेदागमस्य निभृतम् वजेदद्युत्सनम् भूयो यजतश्चिकेत अध्वर्यभोजो दिव्यस्य वस्वोजः पार्थिवस्य क्षम्यस्य राजा समोद्धरन्न वृणता जभेरेन्द्रम् सोमेभिस्तो अस्तु अस्मभ्यम् तद्वसो दानाय राधः समर्थयस्व बहुदेव सव्यम् इन्द्रयश्चित्रम् श्रवस्य अनुद्योन्मृगद्वारेम विदधे सुवीराः प्रधान्वस्य महतो महानि सत्या सत्यस्य करणानि वोचम् मृगद्रुगेष्वमिवत्सुदस्यास्य मधे अहिमिन्द्रो जघान अपंसेद्यामस्तमा यद्बृहन्तमारोदासी अवृणदन्तरिक्षम् सधारयत्पृथिवीम् अप्रसच्च सोमस्य दामध इन्द्रश्चकार सद्मेवप्राचो विमीमायमानेर्वज्रेणखान्यतृणन्नदीनाः वृथा सृजत्पतिभृद्दीर्घजातैः सोमस्य दामध इन्द्रश्चकार सर्प्रभोर्वेण्वरिगत्या दभीतेर्विश्वमधागायुदमिद्धे अग्नौ सङ्गोभिरस्वैरसृजद्रथे विश्वमस्य रामदयिन्द्रश्चकार श्रयीम् मयीम् धुलिमेतोररम्नात्सो अस्मावृण पारय स्वस्ति तव उत्स्नाय नजिमभिप्रतस्थ स्वमस्य रामदयिन्द्रश्चकार सोदञ्जम् सिन्धुमरिणान्महित्वा वज्रेण उदसस्रम् पीपेष अजवसो जबिनीभिर्विदृशन् सोमस्य रामदयिन्द्रश्चकार स विद्वाङ्गोहम् गणीनामाविर्भवन्मृगदिष्टत्परावृग् प्रतिश्रोणस्थाद्या अनगदष्ट सोमस्य रामदयिन्द्रश्चकार भिनद्वलमङ्गीरोभिर्गृणानो विपर्वतस्य दृम्भिदान्यैरत् ऋणग्रोधांसि कृत्रिमान्येषाम् सोमस्य रामदयिन्द्रश्चकार स्वप्नेनाभ्युव्याचमूरिन्धनिम् च जघन्तरस्यम् प्रदधीमावः सम्भीचिदत्र विविधे हिरण्यम् सोमस्य रामदयिन्द्रश्चकार नूनम् जाते प्रतिवरम् चरित्रे दूहीयदिन्द्रदक्षिणामघोनी शिक्षा स्तोत्रभ्यो माति धद्भगो न बृहद्वदेव विदधे सुवीराः
नमस्सताम् ज्येष्ठतमाय सुष्टुतिमग्नामेव समिधाने हविर्भरे इन्द्रामजुर्यम् जलयन्तमुक्षितम् सनाज्जिवाः नमवासे हवामहे यस्मादिन्द्राद्बृहदः किञ्चने मृते विश्वाहन्यस्मिन् संहृदाधिवीर्याक्षरे सोमम् तन्वी ईसहोमहो हस्ते वज्रम् भरति शीर्षणि कृतम् रक्षोणीभ्याम् परिभ्रेत इन्द्रियम् न स मुद्रैः पर्वतैरिन्द्रथेरसाः न ते वज्रमन्वस्नोदिकश्च न यदासुभिः पदासि योजना पुरु निःश्वेह्यस्मै यदाय दृष्णवे कृतम् फलम् निवृढभाजसश्च ते वृषायजस्व हविषा विदृष्टरः पिबेन्द्रसोमम् वृषभेन भानुना वृष्टः कोसः पवते मध्व भूर्मिर्वृषभान्नाय वृषभाय माधवे वृषणाद्धर्यो वृषभासो अद्राजो वृषणम् सोमम् वृषभाय सुष्वति वृषा ते वज्र उदते वृषारथो वृषणाहरी वृषभान्यायुधा वृष्णो मदस्य वृषभत्वमेशिर इन्द्रसोमस्य वृषभस्य दृक्भिः प्रतेनाभन्नसमानेव च शुभम् ब्रह्मणायामि समानेषु दाधीषिः कुमिन्नो अस्य वचासो निबोधेषदिन्द्रमोत्सन्नवसूरस्य चामहे पुरासम् बाधादभ्यावृत्सनो धेनन्न वत्सम् जवासस्य विद्युषी सकृत्सुते सुमतिभिस्वतक्रतो संवत्नी भिन्नवृषणो नसीमहि नूनम् जाते प्रतिपरम् जरित्रे दूहेयदिन्द्रलक्ष्मीनामघोरी शिक्षास्तोदृभ्यो माति दद्भगो नो बृहद्वदेम विदथे सुवीराः तदस्मै नव्यावङ्गिरस्वदर्च सुष्पायदस्य प्रत्नधोदीरते विश्वायद्गोत्रा सह सापरीमृतामधे सोमस्य शृङ्गिरान्यीरायत् स भोजयोः प्रथमा यथाय स भोजो विमानो महिमानमातीरत् शूरोजो युत्सुधर्मम् परिव्यत शीर्षणिजाम् महिना प्रत्यमुञ्चत अधाकृणोः प्रथमम् वीर्यम् महद्यस्याग्रे ब्रह्मणा सुष्ममैरयः तथेष्टेन हर्यस्वेन विच्युता प्रदीरयः शिश्रते सध्या पृथग् अधायो विश्वा भुवनाभिमज्मलेः सानकृत्प्रवाजा अभ्यबद्धत आद्रोदसीज्योतिषामन्निरातनोत्सीव्यन्तमाम् सुजुधीता समव्ययत् स प्राचीनान् पर्वतान् ब्रह्मलोजसाधराचीनमकृणोदपामपाः अधारयत् पृथिवीम् विश्वधाय समस्तभ्रान्माजाद्यामवस्रसाः सा स्मारम् बाहुभ्याङ्गम् पिताकृणाद्विश्वस्मादाधनुषो वेद सस्परि येना पृथिव्याम् निकृगम् सयध्येवज्रेण हत्यवृणक्तविश्वनीः मायूरेव मित्रोऽस्य च सती स मानादासद स्वामी ये भगम् प्रकेतमुपमास्याभरदद्धि भागम् तन्वो ओजेन मामहाः भोजन् त्वामिन्द्रमयम् को वेम ददिष्टमिन्द्रापाम् शिवाजान् अभिण्ठीन्द्रजित्रजानभूतीर्घृणन्निन्द्रवस्य सोनः नूनम् सा ते प्रतिपरम् जरित्रे दूहीयदिन्द्रदक्षिणामघोनी शिक्षास्तोदृभ्यो माति धद्भगो नो बृहद्वदेम विदथे सुवीराः प्रातारथो नवो योजितस्निश्चतुर्युगस्त्रिगसः सप्तरश्मिः दारिद्रो मनुष्यस्वरुषास्व युष्टिभिर्मतिभीरम् स्योऽभूत् सा स्मारम् प्रथमम् सद्वितीयमुतो तृतीयम् मनोढस्सहोदा अन्यस्या गर्भमन्यभूजनम् दसो अन्येभिः स्रजते जेन्यो वृषा हरेणुकम् रथ इन्द्रस्य योजमायै सूक्तेन पतसानवेन मोषत्वा मन्त्र बहो
प्रानिरीरमन्यजमानासो अन्ये आद्वाभ्याम् हरिभ्यामिन्द्रयाह्या चतुर्भिराषड्भिर्भूयमानः आष्टाभिर्दशभिः सोमपेयमयम् सुतः सोमखवामृतस्कः आविम् सत्यांसदायाह्यर्वाणासत्वारिंसदा हरिभिर्युजानः आपञ्चाशता सुरथेभिरिन्द्रा षष्ट्या सप्तत्यासो भवेयम् आसीत्या न भत्याया ह्यर्वाणा सते न हरिभिरुच्यमानः अयम् किले सुनहोत्रेषु सोमयिन्द्रत्वाजा परिषिक्तो मदाय मम ब्रह्मेन्द्रया ह्यच्छामि स्वाहरीधुरिश्वारथस्य पुरुत्राहि विगव्यो बहुथास्मिन्सोरसमाने मादयस्व नम इन्द्रेण सख्यम् विलोषदस्मभ्यामस्य दक्षिणादुहीत उपज्येष्ठेऽवरूथेकभस्तौ प्राये प्राये जिगीवाम् सस्याम नूनम् स ते प्रतिवरम् चरित्रे दूहीयजिम् रदक्षिणामघोनी शिक्षा स्तोतृभ्यो मातिधग्भगो नो बृहद्वदेवमिदथे सुवीराः अपायस्यान्त सोमदायमनीषिणः सुभानस्य प्रजातः यस्मिन्निन्द्रः पृथिवीवावृधानवोको दधे ब्रह्मण्यन्तश्च नराः अस्य मन्दानो मध्वो वज्रहस्तो हिमिन्द्रो अह्नोवृतम् विवृश्चत् प्रयत्वजोनसुसराण्यच्छा प्रजाम् सृजनदीनाम् चक्रमन्त समाहीन इन्द्रो अर्णो अपाम् भैरयदहिहाच्छा समुद्रम् अजरजत्सूर्यम् विरद्गा अग्नान्धाम् वजुनानि साधत् सो अप्रतिजमन वे ब्रूणीन्द्रो दासद्दासुटे हन्ति भृत्रम् सद्यो यो नृभ्यो अदसायो भूत्पस्पृधानेभ्यः सूर्यस्य सातौ ससंहत इन्द्रः सूर्यमा देवो ऋणङ्मत्यायस्तवान् आयद्रयम् गुहतावद्यमस्मै भरतम् संहैतसोदसस्यन् सन्धयः स दिवः साराधये दृष्टमसुषम् कुजमम् कुत्साय दिवो दासाय नमतिम् जनवेन्द्रः पुरोव्यैरच्छम्बरस्य एवादा इन्द्रो यथा महेमश्रवस्यात्मनायन्दः अस्य मदत्साप्तमादुषानानमोपधरदेवस्य बीजोः एवा ते कृत्समदा सूरमन्मावस्य मोनभजुनानि चक्षुः ब्रह्मण्यन्त इन्द्रतेन बीजयिषमोर्जम् सुक्षुजम् सुम्नमः स्युः नूनम् सा ते प्रतिवरम् जनित्रे दूहीयजिन्द्रदक्षिणामघोनी शिक्षा स्तोतृभ्यो माति तद्भगो न बृहद्वदेवमिदथे सुवीराः भजन्ते भज इन्द्रभिद्धिषु नः प्रभरामहे वाजयम् नरथम् विपण्यबोधीध्यतोमनीषा सुन्दमयक्षन्तस्त्वावतोन् त्वन्नायन्दत्वाभिरुदीत्वा यतो भिट्टिपासि जनान् त्वमिनो दासुषोऽवरुचेच्छाधीरभियो रक्षादित्वा स नो युवेन्द्रो जोहोत्रः सखा शिवो नरावस्तु पाता यः संसन्तम् यस्य समानभूतीयजनन्दम् चस्तुबन्तम् च प्रणेषत् तमस्तुरयन्दम् तम् गृणीषे यस्मिन् पुरावा मृदुस्वाहा सतश्च सर्वस्वः कामम् विवरति जानो ब्रह्मण्यतो नूतनस्यायोः सो अङ्गीरसा मुजधार्जुष्मान् ब्रह्मादूतो दिन्नो गातुमिष्णन् मुष्णम् नृषसः सूर्येण स्तवानस्रस्यच्छूर्याणि सह सुद इन्द्रो नाम देवभूर्ध्वो भूवन्मनुषेधस्मदमः अपप्रियपरिषदानस्य सार्वाञ्छिरो भरद्दासस्य सुधावान् शरद्रहेन्द्रः कृष्णयोनिः पुरन्दरो दासीरयद्वि
अजानयन्मनाभेक्षापश्चत्रासंसमविजयमानस्य दूतोद् तस्मै तपस्या अमनोजाय सत्त्वेन्द्राय देवेभिरन्न सातौ प्रतियतस्य वज्रम् बाह्वोद्धर्हत्वेदस्योन् पुराजशीर्निरारीत् नूनम् सा ते प्रतिपरम् चरित्रे दूहीगजिम् प्रदक्षिणा मघोनीः शिक्षा स्तोत्रिभ्यो माति दद्भगो न बृहद्वदेम विदते सुवीराः शिश्वजिते धनजिते स्वर्जिते सत्राजिते ऋजित उर्वराजिते अश्वजिते भोजिते अब्जिते भरेन्द्राय सोमम् यजताय हर्यतम् अभिभुवेऽभिभङ्गाय वन्वजेषाढाय सहमानाय वेधसे सुविग्रजेवह्नाय दुष्टरीतवे सत्रासाहेन मगिन्द्राय वोचर सत्रासाहो जन भक्षो जनम् सहश्च वनो युध्मो अनुजोष मुक्षितः मृतञ्जयसौरिर्विक्ष्माः ऋत इन्द्रस्य वोचम् पृथपाणि वीर्या अनानतो वेषवो दोधतो पदोकम् भीरविश्व असमक्षकाव्यः ज्योतस्वतनो वीडितस्मृतिरिन्द्रस्य यज्ञपुटसः सज्जनत् यज्ञेन घातुमत्तुरो विविद्रिवेधियो हिन्भानाकुशिजो मनीषिणः अभिस्वरा निषदागा वस्य मयिन्द्रे हिन्भानाद्रवीणान्यासत इन्द्रश्रेष्ठा निद्रवीणानि देहि नित्यम् दक्षस्य सुभगत्वमस्मे कोशम् वृजीनामरिष्टिम् धनूनाम् स्वात्मानम् वाचस्सूदिनत्ममह्नाम् दृगदृगेण महिरोजपासिनम् दुर्भिषष्मस्त्रिवत्सोमामपि भद्विष्णुना सुतम् यथापासत् सलीम् ममादमहि कर्म कर्ता वे महामुरम् सैनम् सश्च देवो देवम् सत्यमिन्द्रम् सत्य इन्दुः अधत्विषीमा अभ्योज साक्षिणिम् यथा भवदा रोदसि अपृणतस्य मज्मना प्रवावृधे अधत्तान्यम् जठरे प्रेमरिच्छदसैनम् सश्च देवो देवम् सत्यमिन्द्रम् सत्य इन्दुः सामञ्जातक्रतो न साकमोज सावक्षित साकम् वृद्धो वीर्यैः सा सैर्मृधो विचर्षणिः दाताराधस्तु पदे काव्यम् वसुसैनम् सश्च देवो देवम् सत्यमिन्द्रम् सत्य इन्दुः सत्यन्दर्यम् कृतोपरिन्द्रप्रथमम् पूर्वम् दिवि प्रवाच्यम् कृतम् यद्देवस्य सवसा प्राणिना असुम् ऋणन्नवः भुवद्विश्वमभ्यादेः भवोजसा पितादूर्जम् सदक्रदुर्विदादिषम् गणान्त्वा गणपतिम् भवामहे कविम् कवीनामोपमश्रवस्तवम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः श्रीदसादनम् एवाश्चित्ते असुरजप्रचेदसो बृहस्पते यज्ञियम् भागमानसुः मुस्राजीवसूर्योज्योतिषामहो विश्वेषा विद्यनिता ब्रह्मणामसि आविवाध्यापरिरापस्तमांसि यद्योतिष्मन्तम् प्रथा मृतस्य तिष्ठसि बृहस्पते भीममित्रदम्भनम् रक्षोहणम् गोत्रभिदम् स्वर्भिदम् सुनीतिभिर्नयसित्राय सेजनम् यस्तोभ्यन्दासान्नतमम् हो अश्रवत् ब्रह्मद्विषस्तप नो मन्युमीरसि बृहस्पते महितत्तेः महित्मनम् नतमम् हो नदूरितम् कुतश्चन नाराधयस्तिभिर्नद्वजामिनाः विश्वाजिदस्माध्वनसो विवाधसेयम् सुगोपारक्षसि ब्रह्मणस्पते वर्णो गोपाः प्राधिकृद्वे चक्षणस्तव व्रताय मतिभिर्जरामहे बृहस्पते यो नो अभिह्वरो दधेयस्वादम् मर्मर्तुदुच्छुनाहरस्वती उत वायो नो मर्त्ययादनागसो राजीवामर्तः सानुको मृगाः
बृहस्पते अपदम् वर्तया पदः सुकन्नो अस्यै देववीतये कृधि रातारम् तनूनाम् हवामहेमस्पर्तरधिभक्तारामस्मयम् बृहस्पते देवनिदो निबर्हय माधुरे बाबुत्तारम् सुम्नमुन्नासन् वयम् सुवृथा ब्रह्मणस्पते स्वागावसो मनुष्याद धीमहि यानो दूरे दलितो जातयोऽभिसन्ति जम्भजाता न प्रसाः वयमुत्तमम् धीमहे वजो बृहस्पते पप्रीनासश्रीना जुजा मानो दुःशंस अभिदुच्छदीयत प्रसुशंसा मतिभिस्तारिषीमहि अनानुतो वृषभो जग्मीराहवन्निष्टप्ता सत्रम् मृदानासुसासैः असि सत्यर्णजा ब्रह्मणस्पद उग्रस्य दिद्धमिदा वेणुहर्षिणः अदेवेन मनसा योरिषण्यति सा सामुग्रो मन्यमानो जिघांसति बृहस्पते मा प्रणक्तस्य नो वधो निकर्म मन्युम् दुरेवस्य सर्धतः हरेषु सव्यो नमसो भवद्योगन्तावाजेषु सनीता धनम् धनम् विश्वाजिधर्योऽभिजित्सो मृधो बृहस्पतिर्विव बर्हारथाङ्गिव ये ज्येष्ठजातफलि रक्षसस्तभजे त्वा निदेदधिरे दृष्टवीर्यम् आविस्तकृष्वजतसत्त्वमुख्या अम्बृहस्पते विपरिरापो अद्वय बृहस्पते अधियधर्यो अर्हाद्युमद्युहाधिक्रतो मज्जनेषु यद्धीत यच्छव सर्वप्रजा दलधस्वा सुद्रवीणम् देहि चित्रम् मानस्तेनेभ्यो ये अभिद्बृहस्पते नीरामिनो रिपवोऽन्येषु जागृतुः आदेवानामोह देवि व्रजो हृदि बृहस्पतेन परः साम्नो विदुः शिष्येभ्यो हि त्वा भुवनेभ्यस्मरिष्टा जनः साम्नः साम्नः कविः शरणचतुर्णया ब्रह्मणस्त्वजद्रुहो हन्ता महृतस्य धर्तरि श्रियेव्यजिहीदपर्वतोकवाहम् गोत्रमुदसृजो यतम् गिरः इन्द्रेण युजा तव सापरीवृतम् बृहस्पते निरपामोहुज्यो अर्णवम् ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयन्त जिन्व विश्वम् तद्भद्रम् यदवन्ति देवा बृहद्वदेव विदथे सुवीराः भद्रम् न अपि वादयमनाः ओ हरिः ओमाविड्ढि प्रभृजञ्जलिशेषेराविधे मनवजमहाघ्याड्वान् स्वते सखातव बृहस्पते शीषधस्वतनोः मतिम् योनम् त्वाम्यन मन्यो च सोदादर्धर्मन्युना संवराणि राजावयदच्युता ब्रह्मणस्पतिराजा विषद्वसुमन्तम् विपर्वतम् तद्देवानाम् देवता मा जगत्त्वमस्वत्सम् दृढा प्रदन्तपीडिता उद्गाजदभिनद्ब्रह्मणा बलमगोहत्तमो व्यदक्षयत्स्वाह अस्मास्यमपदम् ब्रह्मणस्पधर्मधूधारमभियमोजसा तृणत् त्वमेव विश्वेमभिरे स्वदृशो बहुसाकम् शिशुजुरुत्समुद्रिणम् सनाता काचिद्भुवना भवेत्त्वा माद्भिः शरद्भिर्दुरो वरम् तवः भयदन्ताजरतो अन्यदन्यजकार भजुना ब्रह्मणस्पतिः अभिरक्षन्तो अभिजयतमानसन्निधिम् पणीनाम् परमम् गुहाहिलम् ते विद्वांसः प्रतिचक्षता पुनर्यत भुआजन्तदुतीयुराविषम् नः प्रतिचक्षता पुनरादातस्थः कवचो महस्पथः
ेवाहुभ्याम् दमिदमग्निमस्मानि न कृष्णो अस्त्यरणो जहुर्हितम् ऋदनजेन क्षिप्रेण ब्रह्मणस्पतिर्यत्र वष्टिप्रददस्मोदिधन्वना अस्य साध्वीर्णभोजाभिरस्यति द्विचक्षसो द्विषजेकम् न यो नयः सतसम् नयस्य वि नयः पुरोहितस्य सुष्ठो दस्य यदि ब्रह्मणस्पतेः चाक्षो यद्वाजम् भरते मतीघनादित्सूर्यस्तपतितप्यदुर्वृथा विभुः प्रभुः प्रथमम् मेघनापतो बृहस्पतेषु विगत्राः निराध्या इमा सातानि वेण्यस्य वाजिनो येन जनाः उभये भुञ्जते विशाः यो वारे वृजने विश्वथा विभुर्महामूरन्वस्वसाममक्षीथ स देवो देवान् प्रदेव प्रसे पृथुर्विश्वे ऋतापरिभोर्ब्रह्मणस्पतिः विश्वम् सत्यम् माघवाना जिवोरितापश्च न प्रमेलन्द्यव्रतम् वाच्छेन्द्रा ब्रह्मणस्पति हविर्नोन्नम् युजेव भाजिना जिगातम् उदाशिष्टा अनो शृण्वन्ति वह्नाय सभेजो विप्रो भरते मतीधना भीरुद्वेष अनुपचरुणमादिस्रः भाजी समिथे ब्रह्मणस्पतिः ब्रह्मणस्पतेरभवद्यथा वसम् सत्यमन्यर्महि कर्मा करिष्यतः योगा कुदा जत्स दिवे विचारभजन्महीव रीतिश्रमदादरत्पृथक् ब्रह्मणस्पते सुयमस्य विश्वः राजस्यामरथ्यो ओमयस्वतः वीरेषु वीरावृन्धिनस्तम् यदीशा नो ब्रह्मणावेषि मेहवम् ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयम् जजिन्व विश्वम् तद्भद्रम् यदवन्ति देवा बृहद्रदेव विदधेः सुवीराः इन्द्रानो अग्निम् बाणवद्वर्षदकृतब्रह्मादूषवद्रातहौ यजत् जातेन जातमधिसप्रसरसृधेयम् यञ्जुजम् दृढते ब्रह्मणस्पतिः वीरेभिर्वीरान्वानवद्वर्षतो गोभीरयम् पप्रथद्बोधवित्मनाः लोकम् च तस्य तनयम् च वर्धते यम् यङ्गिरम् गृणते ब्रह्मणस्पतिः सिन्धर्नक्षोदस्यमीवाम् गृहायतो वृषे भवद्धीङ्भिमच्योजसा अग्नेरेव प्रतिधर्नाकवर्तवेयम् यङ्गिरम् गृणते ब्रह्मणस्पतिः तस्मा अर्हन्ति दिव्यासश्च तस्व सत्त्वाभिप्रथमो घोषो गच्छति अनेभृष्टदविनिर्हन्त्यो च सायम् यञ्जिनम् कृणुते ब्रह्मणस्पतिः तस्मायुद्विश्वे धुनयन्तसिन्धवोच्छिद्रा सर्वदधिरे पुरूणि देवानाम् सुम्ने सुभगस्वये धते यम् यञ्जिनम् कृणुते ब्रह्मणस्पतिः विजृच्छम् सोपरवद्वर्षतो देहे वयम् निजदेहे वयन्तमभ्यासत् प्रावीरिद्वानवद्भृत्सु धृष्टरम् यद्वेद यज्ज्योर्विभजाति भोजनम् यजस्वीर प्रवीहि मना यतो भद्रम् मनक्रनष्टवृत्तरूर्ये हविष्कृणद्व सुभोजदादासि ब्रह्मणस्पतेरव आवृणीमहे स यज्जनेन स विदास जन्मनासपुत्रैर्वाजम् भरते धनानृभिः देवानाम् यः पितरमाविवासति श्रद्धामानाहविषा ब्रह्मणस्पतिम् यो अस्मै हव्यैर्घृतवद्भिरवे धत्प्रतम् राजानायति ब्रह्मणस्पतेः पुरुष्यदेवम् वासो रक्षदीर्षो ॐ होस्तेदस्मा गुरुचक्रिरद्भूतः इमायिरादित्येभ्यो घृतस्नो सनाद्राजभ्यो जुह्वादिहोमि शृणोतु मित्रो अर्जमा भगो नस्तुमिधातो वरु नो दक्षो अंसाः इमां स्तोमम् चक्रतवो मे अद्य मित्रो अर्जमा वरु नो जुषन्त
आदित्या सस्तुजा योधारा भूता अवृजिया हर्जा अरिष्टाः आदित्या स गुरवो गभीरा अलब्धासो दिप्सन्तो भूर्यक्षाः अन्तः पश्यन्ति वृजोत साधु सर्वम् राजभ्यः परमाचिदन्ति धारयन्तादित्या सो जगत्सा देवा विश्वस्य भुवनस्य गोपाः दीर्घादियो रक्षमाणा सुर्यमृता वा नश्चयमाना ऋणानि विद्यामादित्या अवसोम अस्य निदर्जमन् फलाचिन्मजो भू युष्माकम् मित्रावरुणा प्रणीतौ परिश्वभ्रेमधुरितानि विद्या सुगो हि वो अर्जमन्मित्रबन्धानक्षरो वरुणसाधुरस्ति तेनादित्या अधियोजतानो यच्छतानो दुष्परिहन्तु धर्म विवर्तनो अदितीराज पुत्रादिद्वेषाम् सर्जमासुकेभिः बृहन्मित्रस्य वरुणस्य धर्मोपश्याम पुरुवीरा अरिष्टाः तिस्रो भूमे अर्धारयन्त्रे सद्योन्त्रेण व्रता विदधे अन्तरेषाम् ेनादित्या महेवो महित्वम् ददर्जमन्मरुणमित्रदारु श्रीरो जला दिव्या धारयन्त हिरण्यजा सुरजोधारभूताः अस्वप्नजो अनिमिषा अदब्धा गुरुसंसारिदमे मर्त्याय सुम्बिश्वेराम् वरुणा सिराजाय च देवा सुरजे च मर्ताः सलन्नोरास्व सरदो अभिदक्षे श्यामायोम् शिशुधीतानि पूर्वाः तदक्षिणाभिषेकितेन संज्ञानप्राचीनमादित्यालोकपश्चा आज्ञादिद्वसवो धीर्याजिद्युष्पाणीतो अभजम् ज्योतिरस्याम् यो राजभ्यनुतनिभ्यो ददाशयम् वर्धयन्ति पुष्टयश्च नित्याः सदेवाद्यादिप्रथमो रथेन वसुधावा विदधेषु प्रशस्तः सुशीलवः सूजलसा अदब्धमुपक्षेति वृद्धवजासीरः न चिष्टम् घ्यन्त्यन्तीतो न दूराद्यादित्यानाम् भवति प्रणीहितौ अदिते मित्रवरुणोतमृजयद्वो वयम् च क्रमागच्छिदागाः पूर्वस्यामभजम् ज्योतिरञ्जमानो दीर्घाभिनसन्दमिश्राः उभे अस्मै मे वयदः समीचीगोषिकम् सुभगो नाम पुष्यन् उभाक्षया वादयन्नादिभृत्सु भावद्धौ भवतः साधु अस्मै यावो मायाभिद्रुवे यदत्राः पाशा आदित्यारिपवे विधृताः अश्लीपता अतिजेषम् रथेनाहृष्टा पुरा वा सर्वम् स्याम माहम् मघो नावरुणप्रियस्य भूरिदाम्नाभिधन्सूनमापेः मा रायो राजन् श्रियमादवस्ताम् जगद्वदेव विदधेः सुवीराः इदम् कमेलादित्यस्य स्वराजो विश्वा निशान्त्यभ्यस्तु मह्ना अतिजो मन्द्रो यजथाय देवस्सु कीर्तिम् भिक्षे वरुणस्य भूरेः तव व्रते सुभगादस्याम स्वाध्या वरुणदृष्टुवांसाः उपायन पुरसाम् गोमदीना भग्नजो न जरमाणा अनद्यून् तव श्याम पुरुवीरस्य धर्मन्नरुसंसस्य वरुणप्रणेदः यूयन्नः पुत्रादितेन लब्ध्या हरिक्षामध्वम् युज्याय देवाः रसीमादित्यो आसृजद्विधर्ता सिन्धवो वरुणश्च यन्ति अश्राम् यन्ति न विमोचन्ते देव यो न वक्तूरभुजा परिध्वन् विमच्छ्रधायन सदा विभागरिध्यामते वरुणखामृतस्य मातम् दुच्छेदि वयतो धियम् मे मामात्राः सार्यवसः पुरहृतोः अपो संयक्षवरुणभिय संवत्सम् रावृतापो नो मा गृभाय दामेव वत्सात्
द्विमो मध्यम वो नहि त्वदारे निमिषश्चनेशे मालावधैर्वरुणजेत निष्टावेन कृण्वन्तमसुरभ्रीणन्ति मार्ज्योतिडप्रभसथानि गन्धविषो मृषश्रिस्रजो जीवसेनः नमः पुरा ते वरुणोतनो नमुता परम् तु विजातब्रवाम स्वेहि गम् पर्वतेन श्रुतान्यप्रच्युतानि दुर्लभव्रतानि परऋणासा वीरधमत्कृतानि माहम् राजन्नन्यकृतेन भोजम् अव्यष्टायन्न भूयासि ऋणासा नो जीवान्वरुणतासु साधि यो मे राजन्युज्यो भासखा भास्वप्रेर भयम् भीरवे मह्यमाह स्थेलो भाजो दिक्षति नो मृगो भात्वम् तस्माद्गरुणबाह्यस्मान् माहम् मघो नामरुणप्रियस्य भूरिजाम्नाविधंसो न मापेः मा राजो राजन् सुजमालवस्ता मृगद्वदेव विदधेः सुवीराः धृतव्रता आदित्यादिवीरा आरे मत्कर्तरघसूरिवागाः शृण्वतो भोवरो न मित्रदेवाः भद्रस्य विद्वाङ्गमासे हुमेवः यूयम् देवा प्रवादिर्यूयमोजोः यूयम् वेडाम् दुदनुदर्जूजोत अधिक्षत्तारो अभिचक्षवद्धमद्या च न मृणजाता परम् च किमो नवः कृणवामापारेण किंसनेन वसभाव्येन यूयम् नामित्रावरुणादिवेद स्वस्तिमिन्द्रावरुतो दधात हये देवा यूयमिधापयस्थते मृणधनाधमानाज मह्यम् मा भोरथो मध्यमवाहृते भोन्मा युष्मावत्स्वाविषुश्रमिष्म प्रभले गोमिमय भूर्या गोजन्मा पिदेव गितमं सास आरे पासा आरे अघानि देवा मामाधिपुत्रे विमीवग्रभीष्ट अर्वाञ्चो अद्य भवतायत्रा भोहार्दिभजमानो व्ययेयम् राध्वम् नो देवा निजभृगस्यत्राध्वम् कर्तादपदोः यजत्राः माहम् मघो नावरुणप्रियस्य भूरिजाम्नाविधंसो न मापेः मा राजो राजन् सुजमादवस्था मृगद्वदेव विदधेः सुवीराः ऋतम् देवाय गृह्णते स मित्र इन्द्राय हिघ्नेन रामन्दापाः ्यक्तुरवाङ्गियात्या प्रथमः सर्गासाम् यो भृत्राय स नमत्र भरिष्यत्पदम् जनित्री लिजुषा उवाच मधोरथम् धीरजोषामस्मै दिवेदि मेधुनाजोयन्त्यर्थम् ऊर्ध्वो ह्यस्तादध्यन्तरिक्षे धाः भृत्राय प्रवधम् च भार निहम्बसा न उपहीमदुद्रातिग्मायूधो अजयच्छद्रुमिन्द्राः बृहस्पते न पुषा स्वेव विद्यमृगद्वरसो असुरस्य वीरान् यथा जघन्धा दृढता पुराणी देवाज हि शत्रुमस्माकामिन्द्र अमक्षिप दिवो अस्मानमुच्चारेण सत्रम् मन्दसानो निजोर्वाः लोकस्य सातोतरायस्य भूरेः रस्मा अध्वम् कृणुतादिन्द्रकोणाम् प्रहिक्रतम् मृगसोऽयम् वरुथो रथस्य स्थो यजमानस्य चोदौ इन्द्राः सोमाजिवभस्मा अविष्टमस्मिन् भयस्ते कृणुतम् लोकम् नमादमन्नश्रवन्नोदरम् ब्रह्मवोजामासु नो चेति सोमम् यो मे प्रणाद्यो दधद्यो निबोधाद्यो माः सम्बन्धमुपगोऽभिराजत् सरस्वतित्वमस्माङ्गविड्धि मनुत्वदीदृढदेशत्रून् तञ्चिच्छर्धम् दन्दविषीयमानमिन्द्रो हन्ति वृषभम् षण्डीकानाम् यो नः सनत्य उदवाजिघत्नुरभिख्यायतन्ति गितेन विद्या
ऋगस्तत आयुधैर्येषत्रोषन्तम् परिदेहि राजन् अस्माकेभिः सत्ताभिः सुरनूरैर्वीजाः कृधियानि देकत्वाहानि योगभूवन्ननो धूपितासो हत्मे देषामाभरा नो वसूनि तम् वश्रद्धम् मारुतम् त्वम् नयर्गिरोपब्रुवेरपसादीर्जनम् यथायम् दर्ववीरम् दसा महापदजसाधम् श्रुत्यम् दिवे दिवे अस्माकम् मित्रावरुणावतम् रथमादित्यैरुद्रैर्वसुभिश्च चाभुवा प्रजद्वजो नपप्तन्वस्म न स्मरिश्रवस्य बोभिषीवन्दोपनर्षदाः अभस्मानमुदवदासु जोषसो रथम् देवासो अभिभिक्ष्वादयम् यथा सपद्याभिस्तिस्रतो रथः पृथिव्याः सा नौ जङ्घनन्दपाणिभिः उदस्य न इन्द्रो विश्वदर्शनिर्दिवः सर्धेरमारुदेन शुक्रतुः अनुनस्ताद्य मृगाभिरूतिभिरथम् महेशनजेवाजसादये उतस्य देवो भुवनस्य सक्षणिस्त्वष्टाग्नाभिः सजोडाजूजुभद्रथम् इलाभगो बृहद्दिवोदरोदसी पूर्णापुरम् धिरश्विनामधापतीः उदत्ये देवी सुभगे मिथो दृशोरासारक्ता जगतामपीजुवाः यद्वाम् पृथिविरव्य सामजस्थातुश्च वजस्रुवजागुपस्थिरेः उत वश्वम् स मुषिगामिव स्वस्य हिर्बुद्ध्यो भोजयेकबाधुरा सुतरे भुक्षाः स पिता च नो दधेपान्न पादासुरेवाधिया समि एतावो वस्मृज्यताजत्रा अदक्षम् नाजबोनम् च शेषम् शवस्य भोवाजम् चकाराः सप्त्यर्नरथ्यो अहधीतिमस्याः अस्य मेहद्या वा पृथिवीर्धा यतो भूतमभित्रीव च सस्तिषा सदः ययो राजः प्रतरम् ते इदम् पुरगुपस्तुदेव सूजुर्वाम् महोदधे आयोरहन्दभन्मान आभ्योरीरथो दुच्छनाभ्यः मानोऽभियो सख्या विद्धितस्य न स्वम्नायतामनसा तत्त्वे महे अयेन तामनसाम् धेनुम् विप्रेमसस्यतम् अद्याभिरासम् वच सा च वाचिनम् त्वाम् हीनामि पुरुहूत विश्वः रागामकम् शुभमाम् सुष्ठुदेहो मे शृणोतु नः शुभगाबोध दुत्पलाः सेव्यस्तपः सूच्यमानया दधातु वीरम् सदधाय मुख्यम् यास्ते रागे सुभगजः सुपे सोजाभिर्ददासिदासुषेवसूमि ताभिर्ना अद्य सुमना उपाकहितकस्वबोधम् सुभगेरदाना श्रीवारीपृष्टुकेजा देवानाम शिश्वसा जुषस्व हव्यमाहूतम् प्रजाम् देविदिदिग्धिनः यासु बाहुस्वम् गुरुश्रुषु वा बहुसुवरि तस्यै विष्पत्नी रविश्रीणि बाल्यैजुहोदन या गुङ्गोर्यासीनि बाली या राका या सरस्वती इन्द्राणि बह्वभूतये वरुणानि स्वस्तये ओ ज्ञानम् करजस्सु परम्ना अपोवसादादिममुत्पादन्ति आववृत्रान् सदनादृतस्यादिद्धृतेन पृथिवीम् युज्यते द्वादशप्रथयश्चक्रमेकमन्त्रीणि लभ्यानिकबुधश्चीकेत तस्मिन् साकम् त्रिशतानसङ्गमोऽर्पिता षष्ट्यम् न चलासाः
तस्ते स्तनस्य सयोजो वायो भूर्येन विश्वापुष्य शिवार्याणि योरत्र धाव सुविद्यः सुतत्र सरस्वतिमिह धातवेकः यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानस्य चन्द यत्र पूर्वे साध्याः सन्ति देवाः समानमेतदुदकमुच्चैत्यवचाभिः भूमिम् पर्जन्या जिन्वन्दिरिवम् जिन्वन्त्यग्नयाः दिव्यम् सुपर्णम् वाजसम् मृगन्तमपाम् गर्भम् दर्शतमोषधीना अभिमतो वृष्टिभिस्तर्पयन् दंसरस्वन्तमपसेजो हवीमि कया शुभासव गतस्तनीलालमान्या मरुतः सम्मे विक्षोः कया मते कुतजेताः स जेतेऽर्चम् दिसृष्मम् वृषणो वसूया कस्य ब्रह्मा निजदुषर्युवा नः को अध्वरे मरुतावभक्त श्येनाङ्गे भद्रजतो अन्तरिक्षेकेन महामनसारीरमाम कृतस्त्वमिन्द्रमाहीनः सन्नेको यासि सत्पते किञ्च युद्धा संवृक्षसे समराणः सुभानैर्वोचेस्तन्नो हरिभोजत्ते अस्मे ब्रह्माणि मे मतयः संसुताः सुष्म यत्यप्रभृतो मे अद्रीः आसासते प्रतिहर्यम् युक्थे मा हरिवहतस्तानो अच्छ अतो भजमन्तरेभिर्जानास्वक्षत्रेभिस्तन्वाशुम्भमानाः महोमभिरेताम् उपयुज्महेन्द्रस्वधामर्हिनो बभूथ वा अस्यावो मरुतस्वधासीर्जन्मामेकम् समधत्ता हि गत्ये अहम् यो उग्रस्त विडस्तु विष्मान् विश्वस्य शत्रो रणामम् वधस्मैः भूरि चकर्थयुज्येभिरस्मे स बाणेभिर्वृढभवंस्येभिः भूरे निर्णवामासभिष्टेन्द्र कृत्वा मरुतो यद्वसा वधीर्वृत्रम् मारुत इन्द्रेण स्वेन भामेन च विषो बभूवान् अहमेतामग मे विश्वश्चन्द्रा सुगा अपश्च गदभज्रबाहुः अनुत्तमा ते मघवन्न किर्नुमत्वा वाहङ्गस्ति देवता विधानः न जायमानो न स तेन जातो जानी करिष्यामि प्रावृद्ध एकस्य जन्मे विद्वा अस्तो जो जानुत धृष्वान् कृणवै मनीषा अहम् शु उग्रो मारुतो विधानो यानिच्छमिन्द्रयदीशयेषाम् अहन्दम् मा मरुतस्तोमो अत्र जन्मेन नश्रुत्यम् ब्रह्मचक्र इन्द्राय विष्णे सुमखाय मह्यम् सख्ये सखायस्तन्वे तनुभिः ये वेदेते प्रति मा रोचमाना अनेद्यश्रभजेषो दधानाः सञ्चक्ष्या मरुतश्चन्द्रवन्ना अच्छान्तमे शरजाधातनूनम् कोन्मत्र मरुतो मामहे मप्रजातनसखीङ्गरच्छासखायः मन्मानित्रा अभिवादयम् दयेषाम् भूतनवेदामृतानाम् आजयतु वस्याद्ध्रुवसेनकारुरस्मान् चक्रे मान्यस्य मेधा ओर्वर्तमरुतो विप्रमच्छे वा ब्रह्मानितापो अर्चत् एक वस्तोमो मरुत हियङ्गीर्मान्दार्घस्य मान्यस्य कारोः एषायाशिष्टसन्वे भजाम् विद्यामेघम् मृदनम् जीरदारम् भद्रम् नो अपि वादयमनाः ओ हरिः ओ अर्णुवाचामरभसा
यजन्माने पूर्वम् महित्वम् ऋषभस्य केतवे वैधे वजामन् मरुतस्तु विश्वनो युधेव शक्रास्तभिषाणि कर्तर नित्यम् दसूनम् मधुबिभ्रतमुपक्रीडन् दिक्क्रीडा विदधेषु कृष्वयः नक्षन्ति रुद्रावसानमस्विनम् न मर्धन्ति स्वतापसोऽहमिष्कृतम् यस्माभूमासो अमृता अलासतराजस्पोषम् च हविषा ददासुषे उक्षम् चस्मै मरुतो हिताजीव पुरुरजांसि पयसामयो भुवाः आये रजांसि तवीषीभिरव्यतप्रभजे वासस्वजतासो अध्रजन् भजम् ते विश्वाभुवानानि हर्म्या चित्रो भोजापप्रजता सृष्टिषु यत्तेषयामानदयम् सपर्वताम् दिवो वा पृष्ठम् नर्जा अचुच्यभुः विश्वो भो अज्मन् भयते वनस्पतीरधीयन्ते वप्रजीहितमोषधिः यूयन्ना उग्रामरुदस्सु चेतुनारिष्टग्रामास्सु मतिम् पीवर्तन यत्राबोधिद्यद्रदधिक्रविद्दधीरणादीपश्वस्वधीदेव बर्हणाः प्रस्कम्भदेष्णानभभ्रराधसोलाधृणासो विदधेषु सुष्टूताः अर्चम् त्यर्कम् वीरस्य पीतये विदुर्वीरस्य प्रथमानिपौंस्याः शतभूजिभृत्तमविष्कृते रघात्पूर्भिरक्षतामरुतोऽयमावत जनम् यमुग्रास्तपसो विरप्सिनः पाथनासंसास्तनायस्य पुष्टिषु विश्वानि भद्रामारुतो रथेषु वोमिथ स्पृध्येव तमिषान्याहीतांसेष्वाभप्रपथेषु खादयोक्षोमश्चक्रासमयाविवावृते भूरीणि भद्रानर्येषु बाहुषु वक्षस्सु रुक्मारभसासो अञ्जयाः ंसेष्वेताः पविषक्षुरा अधिपयो न पक्षान्यनुश्रियोधिरे महान्तो मह्ना विद्भो ओविभूतयो दूरे दृशो ये दिव्यादिभस्त्रिभिः मन्द्रासु जिह्मास्वलितादासभिः संमिश्रायन्द्रे मरुतः परिष्टुभाः तद्वस्तु जादा मरुतो महित्वनम् दीर्घम् वो दात्रमदीतेरिवम् व्रतम् इन्द्रश्च नत्यज सा विक्रूणादितज्जनायस्मै सुकृते अराध्वम् तद्वो जाभित्वम् मरुतः परे युगे पुरोगच्छंसमृतासावत मया धियामनवे सुष्टिमाव्या साकम् नरो धंसमेराजिकित्रिरे येन दीर्घम् मरुतसूरवामयुष्माकेन परीण साधुरासः आयत्तदनम् व्रजने जनासयेभिर्यज्ञेभिस्तदभीष्टिमस्याम् येषवस्तोमो मरुतयङ्गीर्मान् धार्यस्य मान्यस्य कारोः एषायासेष्टतन्मे भजाम् विद्यामेषम् मृजनम् जीरदानम् सहस्रम् दयन्द्रोदयो नः सहस्रमिषो हरिवो गोत्तदमाः सहस्रम् राजो मादयध्यै सहस्रणमुपानो यन्तु वाजाः आनोभिर्मरुतो यान्त्वच्छाज्येष्ठेभिर्वा बृहद्दीवैः सुमायाः अथयदेषाम् नियुतः परमाः स भुद्रस्य जिद्धनयम् दपारे निम्यक्षयेषु सुधीता घृता जीहिरण्यनिर्निकुपरानवृष्टिः गुहाचरम् दीवनुषो न जोषा सभावजीविरथ्ये भसन्वाव्य परा शुभ्रायासो व्यव्यासाधारण्येव मरुतो मिमिक्षुः नरो दशी अपनुदन्त घोराजुडन्त वृधम् सख्याय देवाः जोषद्यदी मसुर्या सदध्यैविषीतस्तुकारो दशी नृमणाः सूर्येव विदतो रथम्
लिङ्गात्वेन प्रतीकानभसो नेत्या आस्थापयन्त युवतिम् युवानः शुभे निमिश्रामि यदशेरुभद्रा अर्को यद्वो मरुतो हविष्माङ्का यद्गाधम् सुतसो मोदु पश्यन् ऋतम् विभग्निमग्नो जयेणाम् मरुताम् महिमा सद्यो अस्ति स जायधे मृषमनाहम् यश्चिरा जिध्यनिर्वहते सुभागाः पान्ति मित्रावरुणावभद्याच्च जतीमर्जमो अप्रशस्तान् उदच्च वन्दे अच्युता ध्रुवाणि वा हृदयीम् मरुतो दाति वारः न हीनुवो मरुतो अन्त्यस्मे आराता जिच्छवसो अन्तमापुः ते दृढनाशवदासु सुवांसो नो न द्वेषो धृषदा परिष्टुः भजमद्येन्द्रस्य प्रेष्ठा भयम् स्वो चे महि समर्ये भयम् पुरा महि च नो अनुद्योन्तन्नर्भुक्षा न मनुष्यात् एष भस्तोमो मरुत जियङ्गीर्माहम् दार्घस्य मान्यस्य कारोः एषायासेष्ट तन्मे भजा विद्यामेषम् वृजनम् जीरदानम् यज्ञायज्ञावः समनादो दुर्वनिर्धियम् धियम् बोधे भजाभूतधिद्वे आवोर्वाचः सुविदा जरोदस्योर्महेव वृत्यामवाचे सुभृक्तिभिः मौरासो नये स्वजास्वतमसयिषम् स्वरभिजायम् तधूतयः सहस्रियासो अपान्नोर्मय आसागावो वन्द्याः सो नोक्षणाः सोमासो नये सुदास्तृप्ताम् स वो भृत्सु बीजासो दुपसो नासते ऐषामम् चेडुरम्भिनीवरारभे हस्तेडु खादिश्च कृतिश्च सन्दधे अवस्वयुक्ता दिवावृथा यजुरमत्याः कसया चोदरत्मना अरेण वस्तुभिजाता चवदृढानि जन्मरुतोभ्राज दृष्टयः को भान्तर्मरुदरिष्टिविद्युतो नेदधिग्मनाहन्मे जिह्वया धन्वच्युत इषान्नयामधिपुरुप्रेषाहन्यो नैतसः स्थिरस्य महस्मरम् क्वावरम् मरुतो यस्मिन्नाजय यस्यावय सविसुरे वसंहीतम् व्यद्रेणापदधत्वेणवन्नवम् सादिर्नवोमवती स्वर्वती त्वेषा विपाका मरुतः पिपिष्वति भद्रावो राजः प्रीणतो न दक्षिणा पृथुज्वयी असुर्ये भजञ्जति प्रतिष्ठो भन्ति सिन्धवः पविभ्यो यदभ्रियाम् वाचमुदीरयन्ति अवस्मयन्त विद्युतः पृथिव्याम् यदि घृतम् मरुतः प्रश्नुवन्ति असूतवृष्णर्महतेरणायत्वेषमयाताम् मरुतामनीकम् ते सप्सरासो जनयन्ता भवादित्सुधामीषिराम् पर्यवश्यन् एष भस्तोमो मरुतयङ्गीर्माहन्धार्यस्य मान्यस्य कारोः एषायासेष्टतन्वे भजाम् विद्यामेषम् मृजनम् जीरदानम् महश्चित्तमिन्द्रयत एतान्महश्चेतसिक्तज सोमरुता सो वेधो मरुताम् चिकित्वान् सुम्नावनश्वतमहिप्रेष्ठा अयुज्वरन्द इन्द्रविश्वकृष्टेर्विधानासो निश्चिधो मध्यत्रा मरुताम् मृच्छदुर्धासमानास्वर्मेभस्य प्रधनस्य सातौ अम् यक्षात इन्द्ररिष्टिरस्मे समेम्यभ्वम् मरुतो जुनन्ति अग्निश्चिद्धिष्मा दशेषु सुक्वारापो न दीपम् दधति प्रजाहंसि त्वम् तु न इन्द्रतम् वयम् दावो तिष्ठजा दक्षिणयेव रातिम् स्तुतश्च यास्ते चकलम् तवाजोस्तनन्नमध्वः पीपयन्त वाजैः
वेराया इन्द्रदोषल माः प्रणेतारः कस्य द्विधृतायोः येष्णो मरुतो प्रणयम् द्विजे स्मा पुरागा दूयन्तीव देवाः प्रतिप्रजाहीन्द्रमीनुषो नृन्महः पार्थिवे सदमे यदस्व अथजतेषाम् मृषुबुध्नासयेतास्तीर्थेनार्यः पौंस्यानि तस्थुः प्रतिघोरा नामेता नामयासाम् मरुताम् शृण्वागतामोपब्धिः ये मत्यम् मृतनायन्तमो मैर्नामानन्न पदयम् दसर्गैः ब्रह्माणेभ्य इन्द्रविश्वजन्यारदा मरुद्भिः सुरुधोगो अग्राः सवानेभिस्तपसेवदेवैर्विद्यामेषम् मृजनम् धीरदानम् न नो नमस्ति नो स्वः कस्तद्वेदयदद्भूतम् अनन्यस्य चित्तमभिलम् चरेण्यमुताधीतम् विनश्यति किन्नायन्द्रजिघांसि भ्रातरो मरुतस्तव येभिः कल्पस्व साधिजामानः समरणेऽवधीः किन्नाभ्रातरगश्च सखासन्नति मन्यसे विद्मा हि ते यथा मनोऽस्मभ्यमिन्नगित्ससि अरम् गृण्वन्तु वेदिम् समग्निमिन्धताम् पुरः तत्रामृतस्य वेदनम् यज्ञम् ते दनवावहै सुपते वसूनाम् त्वम् मित्राणाहम् मित्रपते धेष्ठाः इन्द्रत्वम् मरुद्भिः संवदस्वाधप्रासानरथुता हवींषि प्रतीपजेनानमसाहमेमि सूक्तेन भिक्षे सुमतिम् पुराणाम् राणदा मरुतो वेद्याभिर्निहेलो धत्तविमोचध्वमस्वान् एषमस्तोमो मरुतो नमस्वामृता दष्टो मनसाधायि देवाः उपेमायातमनसाजुषानायूयम् निष्ठा नमस यद्वृथासाः स्तुदासो न मरुतो मृणयन्तूतस्तुतो मघवासम्भविष्टः भूर्ध्वानस्कन्दभोम्यावनान्यहानि विश्वा मरुतो जिगीषा अस्मादगन्धविषादीषमानगिन्द्राद्भ्यमरुतो रेजमानः युष्मभ्यम् हव्यानि सीतान्या सन्तान्यारे च क्रमा मृणतानः तेन मानासश्चितयम् प्रपुत्राम् ज्योष्टिषसवसा सस्वादीनाम् स नो मरुद्भिर्वृढभस्रबोधामुग्रमुग्रेभिस्तवीरः सहोदाः ीन्द्रसहीयसौर्वेण्भवा मरुद्भिरवजातहेलाः सुप्रकेतेभिः सा सहिर्दधानो विद्यामेघम् मृजनम् जीरदानम् चित्रोऽस्तु यामश्चित्रभूतीसूदानवः मरुतो अहि भानवः आरे सामस्तुदानभो मरुतरिञ्चति सरुः आरे अस्मायमस्य धा तृणस्कन्दस्य रविषः परिरङ्गसुदानवः ऊर्ध्वान्नः कर्त जीवसे यत्समनभन्या अन्यथा वेरक्ता पदद्वा प्रधानम् सर्वत् गावो धेनवो बर्हिष्यतब्धा यत्सद्मानम् दिव्यम् विवासान् अर्चदृढा मृढभिस्वे तु हव्यैर्मृगो नाश्नो अधियज्जु कुर्यात् परमन्दजर्मनाङ्गोत्तहोता भरदेवर्यो विशुदाय जत्रः न क्षद्धोता परिषद्मिदायन् भरद्गर्भवा सरदः पृथिव्याः रन्धदस्वो रजमानोरुमद्गौरन्तर्धूतो न रोदसीतरद्वाक् घर्माषतरास्मै प्रचौत्राणि देवयन्तो भरन्ते द्विजोषदिन्द्रो दस्मवर्चारा सत्ये वसुज्ञो रथेष्टाः समुष्टिहीन्द्रम् जो हसद्वाजः सूरो मघवाजो रथेष्टाः प्रदेशश्चिज्योधीयान् बृहन् वाङ्गमृहश्चित्रमसो विहन्ता
प्रयदिच्छामाहिनान्द्रभ्यो अश्चरं रोदसी कक्षे एनास्मै संविव्ययिन्द्रो विजनन्न भूमा भक्तिस्वधावाङ्गो बसमी पद्याम् समत्सुत्ता सूरसदामूराणम् प्रभचिन्दमम्बरितम् सयध्यै सजोडसगिन्द्रम् मदे क्षोणे सूरिञ्चिद्य अनुमदम् दिवाजैः ये पाहि ते संसवना समुद्रा भोजत्त आसुमदम् दिदेवीः विश्वाते अनुजोषा भोग्यौ सूरिञ्चिद्यतिधिषवेषिजनान् असामयथा सुषकाय जेन स्वभिष्टयो नरान्न संसैः असद्यथा न इन्द्रो वन्दनेष्ठा सुरोरकर्मनयमानभुक्था विष्पर्धतो नरान्न संसैरस्माका सदिन्द्रो वज्रहस्तः मित्रायुभो न पूर्वजिम् सुसृष्टौ मध्यायुभोपाधिक्षन्तु यज्ञैः यज्ञो युष्मेन्द्रम् कश्चिद्ग्रन्थम् दुहुराणश्चिन्मनसा परियन् तीर्थेनाच्छादादृढा नमोको दीर्घो न सिद्धमागृणोत्यध्वा मोरो न इन्द्रात्र मृत्सुदेवैरस्ति युष्मादयसुष्मिन्न भयाः महस्त्यस्य भीरुणो यव्या हविष्मतो मरुतो मन्ददेहीः एकस्तोमगिन्द्रतुभ्यमस्मे चेतेन गातुम् हरिवो विदो नः आनोहावृत्यासु विदाय देव विद्यामेषम् वृजनम् जीवदानम् त्वम् राजेन्द्रजे च देव रक्षामेन्पाह्यसुरत्तमस्मान् त्वम् सत्त्वा कर्मगवानस्तरुत्रस्त्वम् सत्यवसमानः सहोदाः धनोऽपि स इन्द्रमृद्धवादः सप्त यत्पुरश्रमदारीर्धर्नपद्यार्नायुमे मृत्यम् पुरुत्सायरुन्धीः अजामृत इन्द्रसूरपत्नीर्याश्चेभिः पुरुहूतनूनम् रक्षो अग्निमसुषम् पूर्वजानम् सिंहो न दमे अपाम् शिवस्तोः शेषन्नुत इन्द्रदरस्मिञ्जो नौ प्रशस्तजेपवीरवस्य मह्ना विररन्नांस्य भयद्युधागास्तिष्ठद्धरी दृढता पृष्टवाजान् वह कुत्सविन्द्रयस्मिन् चागम् स्युमन्यो रुद्रावादस्या स्वाहा प्रसूरश्चक्रम् बृहदाधनीकेभिस्पृधो यासि षड्वज्रबाहुः घन्वाङ्गिन्द्रमित्रे रूपम् चोदप्रवृद्धो हरिवो अदासून् रजे पश्यन्नर्यमनम् स चायोस्त्वया सूर्तावहमाना अपत्यम् सर्वत्कविरिन्द्रार्कसा दौक्षाम् दासायो बर्हणीयः करतिश्वमघवादानो चित्रा विदुर्योने कुजवाचम् मृदि स्वेत् सनातात इन्द्रणम् जागुस्सहो न भूवीरणाय पूर्वेः भिनत्पुरो न भिदो अदेवीर्नमो वधदेवस्य पीयोः बन्धुनीरिन्द्रधुनीपदेर्णोरवशीरानश्रवन्तीः प्रयत्स भूमृपदी गुरुवर्णे पारया दुर्वसंयतम् स्वस्ति त्वमस्माकमिन्द्रविश्वधस्य मृगतमो नरान्द्रपादा सर्वो विश्वासाम् स्मृधाम् स होता विद्यामेषम् मृजनम् जीवदानम् मत्स्यवायिते महःपात्रस्येव हरिवो मत्सरोपदाः वृषादे वृष्मयन्दुर्भाजीसहस्रसातमः आनस्ते गन्तुमत्सरो वृषामदोवरेण्यः सह वाङ्गिन्द्रदानसि प्रेतनाशालमद्यः त्वम् विदोरस्सरीदाशोदयो मनुषोरथम् सह वाञ्जस्योपम् व्रतमोषपाद्रह्मशोदिषाः मृषाय सूर्यम् कवे चक्रमीधा नवोजसा वभसुष्णाय वधम् कुत्सम्वादस्याश्वैः
सृष्टिन्दमोहिषेमदोद्युम्निन्दमबुधत्वतो रुद्रघ्नावरिभोविदामम् श्रेष्ठा स्वसादमः यथा पूर्वेभ्यो जरुदभ्य इन्द्रवय जिवामो न दृश्यते बभूथ कामनुत्वादिविदम् जोहवीर्विद्यामेनम् वृजनम् जीवदानम् मत्सीनामस्य जिष्टजयिन्द्रमिन्दो वृषावीश ऋधायमानयन्वसि शत्रुमन्दिनमिन्दसि तस्मिन्नामे स जागिरो यजेकश्च ऋषणीनाम् अनस्वधाय मुख्यतेजमन्नचक्रीषद्वृषा यस्य विश्वारिहस्तजो पञ्चक्षितीनाम् वसु स्वासयस्वयो अस्मद्वग्दिव्ये वासनद्यः असम्बन्धम् समञ्जहि दूना संयो न धेमयाः अस्मभ्यमस्य वेदनम् दद्धि सूरिश्चिदोहते आभोगस्य द्विवर्गसोऽर्केषु सानुषगसत् आजाविन्दस्येन्दो प्रभो बाजेषु बाजिनम् यथा पूर्वेभ्यो जरदृभ्य इन्द्रमय जिवापो न दृश्यते बभूथ आमनत्वानिपितम् जोहवीमि विद्यामेनम् मृजनम् जीरदानम् आचर्षनिप्रावृषभोजनानाम् राजा कृष्टीनाम् पूरुहूत इन्द्राः सुदस्रवस्यन्नभसोपमद्युक्ता हरीवृषणायाह्यर्वाङ्गे ये ते वृषणो वृषभास इन्द्रब्रह्मयुजो वृषरथासो अस्माः आतिष्ठतेभिराजाह्यर्वाङ्गभामहे त्वा सुतयन्द्रसो मे आतिष्ठरथम् वृषणम् वृषादय सुरस्वमत्परिषिक्ता मधूनि युक्ता मृषभ्याम् मृषभक्षिणीनाम् हरिभ्याम् जाहि प्रपतोपमद्रिक् अयम् यज्ञो देहे भजा अयम् विजेध जिमा ब्रह्माण्यजमिन्द्रसोमाः शीर्णम् बलिरातुसरग्रत्पया हि पिबाहिषद्य विमूसाहरी इह वो दृष्टो दयिन्द्रया ह्यर्वाब्रह्माणि मान्यस्य कालोः विद्यापस्तोरवसा विनन्दो विद्याभेषम् वृजनम् जीवदानम् यद्धस्यात इन्द्रसृष्टिरस्ति यया बभूथ चतुर्भ्य भूमि मानः कामम् महयम् दमाधग्विश्वाते अस्याम् पर्याप आयोः न घाराजेन्द्रादभन्नो जानुस्वसाराघ्नवन्तयो नौ आपस्थितस्मै ऋतुका अवेषङ्गमन्नयिन्द्रः सख्या वयश्च चेदानिभिरिन्द्रः प्रत्सुतो रश्रोदाहवन्नाधमानस्य कारोः भर्तारथम् दाजुडागुपाकमुद्यम् दागिरोजति जत्मनाभूत् एवानुभिरिन्द्रः सुश्रवस्याः प्रघातः पृक्षो अभिमित्रिणो अभूत् समर्ययुषस्तवदेविवादिसत्राकरो यजमानस्य संसाः मयाः वयम् घवन्निन्द्रशत्रू नभिष्यामहतो मन्यमानान् त्वम् रातात्मो नो वृधे भूवर्विद्यावेषम् विजनम् जीरदानम् पूर्वेरहम् शरदश्रमाना दोडावस्तो ऋषसो जनयन्तीः विना दिश्रियम् जरिमा तनु नाम द्योरपत्नीर्मृणो जगम्युः ये चिद्धिपूर्वरुदसापासन् साकम् देवेभिरवदन् कृतानि ते चिदवासम् मह्यन्तमापस्वमूलपत्नीर्मृणभिर्जगम्युः न मृणाश्रान्तम् यतवन्दिदेवा विश्वायुस्पृथो अभ्यस्नवाव यया मे तत्र सुजनी समाजम् यत्सम्यम् चामिथुनामभ्यजाव रस्य मारुधः कामागम् विलाजातो अमुदः कुतश्चित् लोपामुद्रावृषणन्नीरीनातिधीरमधीराधयति स्वसन्तम् इमन्नतो ममन्ति तो हृत्सुपीतमुपब्रुवे
यत्सीमाकश्च कृमाकत्सुनैरुका मोहिमत्याः अगस्त्य खनमानः खनित्रैः प्रजामपत्यम् बलमिच्छमानः उभौ वर्णाभिरुग्रः पूर्वोरसत्या देवेष्वासिषो जगाम युगो रजांसि सुयमासो अश्वारथो यद्वाम् पर्यन्नांसि दीयत् हिरण्यजाम् भवयः पृषा जन्मद्भः पिबन्ता वृषसस्रजेते नक्षतो यद्विपत्मनो दर्यस्य प्रयज्योः स्वसा यद्वाम् विश्वमूर्ति भरा दिवा जायेट्टे मधुपाभिषे च युभम् वयुश्रियाजामधत्तम् भक्वमामायामभूर्यङ्गोः अन्तर्यध्वनिनो वामृधत्सु पारो न सुचर्यजते हविष्मान् धर्मम् मधुमन्तमत्र देवो न क्षोदो वृणीतमेषे तद्वान्नरापस्विनापस्वयिष्ठीरथेव चक्रा प्रदीयन्ति मध्वाः आवान् दानाय ममृतीयदस्रागोरोहेण तौग्र्यो न जिव्रीः अपहाक्षोणी स च ते माहीनावाम् जूर्णो वामक्षुरम् भरतो यजत्रा निजद्विवेदेनिजदसुदानोपसुदाविश्वदापुरन्धिम् प्रेषद्मे षद्वा गौरसूरिरामहेत देशो व्रतो न वाजम् पदम् सिद्धिमाञ्जलिदारः सत्यामि पन्यामहे विपनिर्हितावामि अधा सिद्धिष्माश्विनामनिन्द्या बाधो हिष्मा वृषणामन्ति देवम् युवाम् सिद्धिष्मास्य नामरुद्योन्विरुद्रस्य प्रश्रवणस्य धातौ अगस्त्यो नराम् ऋषपदस्तकाराधुनीमजिलयत्सहस्रैः प्रयद्महे महिनारथस्य प्रस्वन्दायाधो मनुषो न होता भद्रम् सूरिभ्य उदभा स्वस्यम् नासत्यादहिराकस्याम म्बाम्रथम् वयमद्याहोवेव स्तोमैरस्विनाशुभिदाजनव्यम् अरिष्टने बिम्ब निद्यामि यानम् विद्यामेढम् वृजनम् धीरदानम् कथम् प्रेष्टाभिषाम्रायीनामध्वर्यन्तायनिनीतो अवा अयम् माम् यज्ञो आकृतप्रशस्तिम् वसुधिति अवीताराजनानाम् आवामस्मासु च यप्पयस्मावातरम् रसो दिव्यासो अत्याः मनोजोर्णो वीतपृष्ठायेन स्वराजो अश्विनाः वहन्तु आवाम् रथो वनिर्न प्रमत्वान् सुप्रबन्धुरस्सु विदाय गम्याः कृष्णस्थादा रामन सोजवीयानः पूर्वो जोधिव्याजः इहे जाता समभावसीतामनेपसा तन्वा आनवभिस्वैः जिष्णर्वा मन्यः सुमघस्य सूरिर्दिवो अन्यः सुभगः पुत्रवोहे प्रवान्यचेरुक्कगुहोवशाम् अनोऽभिसङ्गरूपस्तदानि गम्याः अन्यस्य भीमयम् दमादैर्मध्यारजांस्यस्विनाभिघोषैः दवाम् शरद्वान् मृढवो न निषात् पूर्वीरिढस्तरधिमद्भजिष्णन् ये वैरन्यस्य भीमयम् दमादैर्वेढन्तीरूर्ध्वा नद्यो नागोः असर्जिभांस्तवीरा वेदसागेर्बाढे अश्विना त्रेधाक्षरन्ति उपस्तुतावमतम् नाधमानम् यामन्नया मञ्छृणुसम्भवम् मे उदस्या वाम् कृशतो भत्स सोगे स्त्रीबिन्वते नृन् विषा वाम् मेघो वृषणापि पाचकोर्नसे के मनुषोदसस्यन् युवाम् भूषे वाश्विना पुरन्धिरग्निमुषाम् न जगदे भविष्मान् कुवे यद्वाम् वरिभस्याद्रे राजो विद्यामेढम् वृजनम् जीरदानम्
अभूदिदम् मलिनमोषभूषदारथो वृषन् वान्मदामनीषिणः यम् जिन्वाधिष्ण्या विश्वला वसूदिगोलपाता सुकृते सुजंव्रता इन्द्रतमाहिधिष्ण्या भरुत्तमादस्वादम् दृष्ट्वा रथ्या रथीतमा पूर्णम् रथमिम् वेधे मध्वाचिकम् तेन दास्वान्तो अश्विना किमत्र दस्राकृणशक्तिमा साधे जनो यः कश्चिदः ब्रह्महीयते अतिक्रमिष्टम् जुगतम् फलेन संयोनिर्विप्रायकृणुतम् वचस्य मे जम्भजतमभितो राज दस्सु नो हतम् मृधो विदसुस्तान्यश्विना वाचम् वाचम् जितो रत्नीम् कृतमुभासम् तम् नासत्यापतम् मम इममेतम् चक्रतः सिन्धुरप्लवमाह मन्वन्तम् पक्षिणम् तौग्र्यायकम् येन देवत्रावनसा निरोधः सुपप्तनीपे तथोक्षोदसो महः अवविद्धम् तौग्र्यमत्स्वा अन्तरनारम्भणे तमसि प्रविद्धम् चरस्रोणाभोजठलस्य जुष्टाबुदस्विभ्याभिषिताः पारयन्ति कस्मिद्वृक्षो निष्ठितो मध्ये अन्नसोऽयम् तौग्र्यो नाधितः पर्यशस्वजत् अन्नामृगस्य पदोरिवारभवदस्विनामोहदुःश्रोमदायकम् तद्वान्नरानाद्यामनुष्याद्यद्वामानासमुचतमवोचन् अस्मादद्य सदस सोम्यादा विद्याभेणम् वृजनम् जीरदानम् अञ्जाथामनसो योजवीयान्त्रबन्धुरो वृषणाय स्त्रीचक्रः येनोपजाथः सुकृतो द्रोणम् कृधातूनापदधोभिर्नपन्नैः सुभद्रथो वर्तते यन्न भिक्षायत्तिष्ठाधकृतो मन्दानो वृक्षे वपुर्वपुष्यास चतामियङ्गीर्दिवोदो हित्रोषसासजेथे आदिष्टतम् सुवृतम् यो रथो वामनो व्रता निवर्तते हविष्मान् येन नराणा सत्येषयध्यै भक्तिर्जातस्तन जायत्मने च मृगो मा भृगीराजदर्शीन्मा परिवर्तमुतवादि धत्तम् अयम् वाम् भागो निहित इयङ्गीर्दस्राभिमे वाम् निधयो मधूनाम् युवाम् गोदामः पूर्वीणोऽद्रिर्दस्राहवदेव देहविष्पाने निसन्नदिष्टाभि जूये भजन्तामेहमम् न सत्योपजातम् अदारेपदमस्य प्रतिभाम् सोमो अश्विनावधायि देहजातम् प्रतिभिर्देवजानैर्विद्यामेहम् वृजनम् जीरदानम् भद्रम् नो अपि वादयमनाः ओ हरिः ओ पावाद्यदा परम् भूमे मोच्छन्द्याबुधिबन्धिरुक्तैः सत्यागुहजित्सन्दावर्यो जिवो न पाता सुदास्तराय अस्मे पूर्वमेषणामादये धावत्पणीर्हरतमूर्ण्यावदन्ता श्रुतम् मे अच्छोक्तिभिर्मदीरामेष्ठानराणि चेतारा च कर्णैः श्रिये पूर्णन्विषुकृदेव देवाना सत्यावहतुम् सूर्यायाः भच्छन्देवाङ्कगुहासु जाता युगाजूर्णेमवरुणस्य भूरेः अस्मे सामाम् माध्वीराजिरस्तु स्तोमम् विनोदम् मान्यस्य कारोः अनुजद्वाम् श्रमस्यासुदानो सुवीर्याय दर्शनयो वदन्ति एकवाम् सोमो अश्विनावधारिमानेभिर्मघवानासु भृक्ति यातम् भक्तिस्तन यायत्मने चागस्त्येनासत्यावदन्ता
अधारिष्मतमासस्पारमस्य प्रतिभां सोमो अश्विनावधायि एहयातम् पथिभिर्देवयानैर्विद्यामेहम् वृजनम् जीर्णदारम् कदरा पूर्वा कदरा पराजोः कथा जाते कवयः को विवेद विश्वात्मनाभिभृतो यद्धनामविवर्ते देहानी चक्रियेव भूरिन्द्वे अचरन्ति चरन्तम् पद्बन्धम् गर्भामपदी दधाते नित्यम् न सूनम् पित्रोरुपस्थेत्यावारक्षतम् पृथिवीनो अभ्वात् नेहो दात्रमदीतेरनर्वम् भुवे स्वर्वदवधम् नमस्वत् भद्रोदसी जनयतम् च पित्रेत्यावारक्षतम् पृथिवीनो अभ्वात् अतप्यमाने अवसावन्ति अनुष्यामरोदसी देवपुत्रे उभे देवानामुभयेभिरह्नाम् जावारक्षतम् पृथिवीनो अभ्वात् सङ्गच्छमाने युवति समन्ते सुधा राजामि मित्रोरुपस्थे अभिजिघ्रन्ति भुवनस्य नाभिञ्जावारक्षतम् पृथिवीनो अभ्वात् गुर्वे सत्मानि बृहति हृदेन हुमे देवानामवासागरित्री दधा देये अमृतम् सुप्रतीकेद्यावारक्षतम् पृथिवीनो अभ्वात् उर्वी पृथ्वी बहुले दूरे अनन्ते उपब्रुवे नमसा यज्ञे अस्मिन् दधा देये सुपते सुप्रतूर्तीद्यावारक्षतम् पृथिवीनो अभ्वात् देवान् वायच्च कृमागच्छिदा